कनाडायाः प्रधानमन्त्री जस्टिन् ट्रूडो प्रधानमन्त्रिणा मोदिना साकं दूरभाषमाध्यमेन सम्भाषणम् अकरोत्। ट्रूडोवर्येण प्रधानमन्त्रिणं प्रति कोविड-19 प्रतिरोधी सूच्यौषधाय आग्रहः कृतः। नरेन्द्रमोदिना अपि कनाडादेशाय सूच्यौषध आपूर्तये आश्वासितः। प्रधानमन्त्रिणा नरेन्द्रमोदिना वैश्विक सतत विकास शिखर सम्मेलनस्य 21+200तमस्य उद्घाटनम् अकरोत्। शिखर सम्मेलनस्य 20तमं संस्करणं फरवरी मासस्य 10 दिनाङ्कात् 12 दिनाङ्कात् दृश्यश्रव्यतन्त्रमाध्यमेन आयोजयिष्यते। संसदः उभयोः सदनयोः केन्द्रीयम् आयव्ययपत्रकम् अभिलक्ष्य चर्चा अनुवर्तिष्यते। अपि च अद्य रक्षामन्त्री राजनाथसिंहः उच्चसदने पूर्वीय लद्दाखस्य वर्तमानस्थितिम् अभिलक्ष्य विवेचनां विधास्यति। भारतीय जनसंघस्य सह संस्थापकस्य पण्डित दीनदयालोपाध्यायस्य अद्य पुण्यतिथिः वर्तते। एतदभिलक्ष्य भारतीय जनता पार्टीति दलेन अद्यतनं दिनं समर्पणदिवसत्वेन परिपाल्यते। सूचना प्राविधिक मन्त्रालयेन उत्तेजक भ्रामक सन्देशान् आलक्ष्य ट्विटर तन्त्रं तर्जितम्। सूचना प्राविधिक मन्त्रालयस्य सचिवेन सह ट्विटर प्रतिनिधीनाम् उपवेशनम् एकम् आकारितम्। अभिवादये, अहमस्मि हेमलता। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तृतीकृताः। कनाडायाः प्रधानमन्त्री जस्टिन् ट्रूडो प्रधानमन्त्रिणा मोदिना साकं दूरभाषमाध्यमेन सम्भाषणम् अकरोत्। ट्रूडोवर्येण प्रधानमन्त्रिणं प्रति कोविड-19 प्रतिरोधी सूच्यौषधाय आग्रहः कृतः। नरेन्द्रमोदिना अपि कनाडादेशाय सूच्यौषध आपूर्तये आश्वासितः। भारतस्य सूच्यौषध मैत्री अभियानस्य चर्चा सम्पूर्णेऽपि विश्वे अस्ति। अपि च सूच्यौषधस्य भूरि प्रशंसा अपि भवति। ह्यः कनाडायाः प्रधानमन्त्री जस्टिन् ट्रूडो प्रधानमन्त्रिणा नरेन्द्रमोदिना साकं सम्भाषितवान्। तेन कनाडायां साम्प्रतिक कोरोना स्थितिविषये सविस्तारं संसूचितम्। सूच्यौषधस्य आवश्यकता अपि सूचिता। श्रीमता मोदिना अपि कनाडादेशाय सूच्यौषधापूर्तये आश्वासितः। यथा भारतेन अन्येभ्यः देशेभ्यः सूच्यौषधं प्रदीयते। अनन्तरं मोदिना स्वीय ट्वीटालेखे अलिखत् यत् मित्रेण ट्रूडो वर्येण सह दूरभाषिक सम्भाषणं विधाय महान् हर्षः अभवत्। मया सह आश्वासितः यत् कनाडा देशेन अभियाचित कोविड औषधिसूच्यौषधापूर्तिं विधातुं भारतेन सर्वविधाः प्रयासाः विधास्यन्ते। एतदतिरिच्य अस्माभिः ऋतुदशा परिवर्तन वैश्विकार्थिक स्थिति सदृशेषु नैकेषु महत्वपूर्ण विषयेषु चर्चा विहिता। कोरोनां विरुध्य अनुवर्तमाने संघर्षे भारतेन अधुनावधि नैकेभ्यः देशेभ्यः कोरोना संक्रमण प्रतिरोधी सूच्यौषधापूर्तिः विहिता अस्ति। पूर्वमपि नैकैः देशैः भारतनिर्मितानि संक्रमण प्रतिरोधी सूच्यौषधानि प्रयुक्तानि। साम्प्रतं मैत्रीभावानुरूपं स्वदेशनिर्मितानि कोरोना संक्रमण प्रतिरोधी सूच्यौषधानि बार्बाडोस डोमिनिके साम्प्रतानि। सूच्यौषध प्रत्यनन्तरं डोमिनिकीय गणराज्यस्य प्रधानमन्त्रिणा रूजवेल्ट स्केरिटेन् प्रधानमन्त्री नरेन्द्रमोदी भारतीयाश्च भृशं प्रशंसिताः। लोकसभायां राष्ट्रपतेः अभिभाषणस्य धन्यवाद प्रस्तावम् अधिकृत्य संजात चर्चा संबद्धान् प्रश्नान् समुत्तरन् प्रधानमन्त्री नरेन्द्र मोदी स्वपक्षतः प्रशासन पक्षतश्च नैकान् महत्वपूर्णान् विषयान् उपस्थापितवान्। प्रधानमन्त्री सबलं प्रत्यपादयत् यत् कोरोनायाः असाधारण परिस्थितिषु अपि भारतस्य क्षमताम् आलक्ष्य विहिताक्षेपाः भारतीयैः स्वीय दृढेच्छा शक्तिबलेन साधु समुत्तरिताः।
भारतीय जनसंघस्य सह संस्थापकस्य पंडित दीनदयालोपाध्यायस्य अद्य पुण्यतिथिः वर्तते। एतदभिलक्ष्य भारतीय जनता पार्टी इति दलेन अद्यतनं दिनं समर्पणदिवसत्वेन परिपाल्यते। उपाध्यायवर्येण 51-अधिकोनविंशतिशततमे वर्षे भारतीय जनसंघस्य स्थापना कृता आसीत्। 68-अधिकोनविंशतिशततमे वर्षे फरवरी मासस्य 11 दिनाङ्के पंडितः दीनदयालः दिवङ्गतः। अद्य अम्बेडकर इंटरनेशनल सेंटर स्थले एकः कार्यक्रमः आयोज्यते यत्र सांसदाः उपस्थास्यन्ते। प्रधानमंत्री नरेंद्र मोदी प्रातः 11 वादने समर्पण दिवस कार्यक्रमे पंडित दीनदयालोपाध्यायस्य जीवन बलिदान विषयम् आधृत्य भाजपा दलीयान् सांसदान् संबोधयिष्यति। प्रधानमन्त्रिणम् अतिरिच्य भाजपा दलाध्यक्षः जगत प्रकाश नड्डा अपि प्रातः सायं च संबोधयिष्यति। प्रधानमन्त्रिणा नरेंद्र मोदिना विश्व सतत विकास शिखर सम्मेलनस्य 21-अधिक-2000तमस्य उद्घाटनम् अकरोत्। शिखर सम्मेलनस्य 20तमं संस्करणं फरवरी मासस्य 10 दिनाङ्कात् दृश्यश्रव्यमाध्यमेन आयोजयिष्यते। अस्मिन् सम्मेलने नैके देशाः, राष्ट्रप्रमुखशिक्षाविदः, जलवायु वैज्ञानिकाः, ऋतुदशा परिवर्तन विषये कार्यं कुर्वन्तः कार्यकर्तारः सम्मिलिताः वर्तन्ते। प्रधानमन्त्रिणा नरेंद्र मोदिना दृश्यश्रव्यतन्त्रमाध्यमेन सम्मेलनं सम्बोधयता उक्तं च आगामी समये द्वाभ्यां बिन्दुभ्यां मानवतायाः विकासयात्राः परिभाषयिष्यतः। The road to fighting climate change is through climate justice. At the root of climate justice is the principle of being large-hearted. Climate justice is also about thinking of the bigger and long-term picture. The sad reality is changes in the environment and natural disasters impact the poor the most. वैश्विक सतत विकास शिखर सम्मेलनम् 21-अधिक-2000तमं संबोधयता पर्यावरण ऋतुदशा परिवर्तन मंत्रिणा प्रकाश जावडेकरेण कथितं यत् ऋतुदशा परिवर्तन विषये भारत सर्वकारैः कृतकार्याणां प्रशंसा 4 अन्ताराष्ट्रिय प्रतिवेदनेषु अपि कृता अस्ति। United Nations Environment Program Emission Gap Report, other is Climate Change Action Tracker Report, third is Climate Change Performance Index, and fourth is Transparency Report. All these 4 reports say that India under Prime Minister Modi is leading from the front and is implementing all its pledges much well before time. प्रकाश जावडेकरेण कथितं यत् पर्यावरणस्य अभियानविषये भारतम् अग्रगणी भूमिका निभालयत् अस्ति। तेन इतोपि कथितं यत् ऋतुदशा परिवर्तनस्य समस्या अपाकर्तुं भारत सर्वकारः प्रयासरतः अस्ति। अस्मिन्नेव क्रमे महत्वपूर्णो निर्णयो गृहीतः। तेन भणितं यत् कार्बन वात्युत्सर्जने न्यूनता आगता। We have reduced emission intensity, we have increased forest, we have also given new target of restoration of degraded land, and with 90 gigawatts of renewable, we will definitely achieve target given by Prime Minister of 450 gigawatts. This will give India a leading position. संसदः उभयोः सदनयोः केन्द्रीयम् आयव्ययपत्रकम् अभिलक्ष्य चर्चा अनुवर्तिष्यते। अपि च अद्य रक्षामन्त्री राजनाथ सिंहः उच्चसदने पूर्वीय लद्दाखस्य वर्तमानस्थितिम् अभिलक्ष्य विवेचनां विधास्यति। इतः प्राक् गतवासरे आयव्ययपत्रकम् अभिलक्ष्य विहितचर्चायां पक्षविपक्षी दलानां सदस्याः सहभागित्वम् आवहन्।
सूचना प्राविधिक मंत्रालयेन उत्तेजक भ्रामक संदेशान् आलक्ष्य ट्विटर तंत्रं तर्जितम्। सूचना प्राविधिक मंत्रालयस्य सचिवेन सह ट्विटर प्रतिनिधीनाम् उपवेशनम् एकम् आकारितम्, यत्र उक्तं यत् भारते कार्यरतानि अन्यानि व्यावसायिक प्रतिष्ठानानि इव ट्विटर अपि भारतीय विधीनाम् अनुपालनं करणीयम् एव। उत्तराखण्डे आपत् प्रभावित क्षेत्रेषु मृतकानां संख्या एधित्वा प्रायः 34 संवृत्तास्ति। साम्प्रतिमपि प्रायः 74,100 जनाः विलुप्ताः सूच्यन्ते। तत्र साहाय्योद्धार कार्याणि प्रवर्तन्ते। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्। Your